नमो भगवते वासुदेवाय। अथ चतुर्विंशोऽध्यायः। राजोवाच भगवन् श्रोतुमिच्छामि हरेरद्भुतकर्मणः अवतारकथामाद्यां मायामत्स्यविडम्बनं यदर्थमदधादरूपं मात्स्यं लोकजुगुप्सितं तमः प्रकृतिदुर्मर्षं कर्मग्रस्तैवेश्वरः एतन्नो भगवन् सर्वं यथावद् वक्तुमर्हसि उत्तमश्लोकचरितं सर्वलोकसुखावहं। सूत उवाच इत्युक्तो विष्णुरातेन भगवान् बादरायणिः उवाच चरितं विष्णोर्मत्स्यरूपेण यत्कृतं। श्रीशुक उवाच गोविप्रसुरसाधूनां छन्दसामपि चेश्वरः रक्षामिच्छन्स्तनूर्धत्ते धर्मस्यार्थस्य चैव हि उच्चावचेषु भूतेषु चरन् वायुरिवेश्वरः नोच्चावचत्वं भजते निर्गुणत्वाद्धियो गुणैः आसीदतीतकल्पान्ते ब्राह्मो नैमित्तिको लयः समुद्रोपप्लुतास्तत्र लोका भूरादयो नृप कालेन गतनिद्रस्य धातुः शिशैशोर्बली मुखतो निःसृतान् वेदान् हयग्रीवोऽन्तिके हरत् ज्ञात्वा तद्दानवेन्द्रस्य हयग्रीवस्य चेष्टितं दधार सफरीरूपं भगवान् हरिरीश्वरः तत्र राजऋषिः कश्चिन् नाम्ना सत्यव्रतो महान् नारायणपरो तप्यत् तपः ससलिलासनः योऽसावस्मिन् महाकल्पे तनयः स विवस्वतः श्राद्धदेव इति ख्यातो मनुत्वे हरिणार्पितः एकदा कृतमालायां कुर्वतो जलतर्पणं तस्याञ्जल्युदके काचित् छफर्येकाभ्यपद्यत सत्यव्रतोऽञ्जलिगतां सहतो येन भारत उत्ससर्जनदीतो ये सफरीं द्रविडेश्वरः तमाह सातिकरुणं महाकारुणिकं नृपं यादोभ्यो ज्ञातिघातिभ्यो दीनां मां दीनवत्सल कथं विसृजसे राजन् भीतामस्मिन् सरिज्जले तमात्मनोऽनुग्रहार्थं प्रीत्या मत्स्यवपुर्धरम् अजानन् रक्षणार्थाय सफर्याः स मनो दधे तस्या दीनतरं वाक्यमाश्रुत्य स महीपतिः कलशाप्सु निधायैनां दयालुर्निन्य आश्रमं सा तु तत्रैकरात्रेण वर्धमानाकमण्डलौ अलब्ध्वात्मावकाशं वा इदमाह महीपतिं नाहं कमण्डलावस्मिन् कृच्छ्रं वस्तुमिहोत्सहे कल्पयौकः सुविपुलं यत्राहं निवसे सुखं स एनां तत आदाय न्यधादौ दञ्चनोदके तत्र क्षिप्ता मुहूर्तेन हस्तत्रयमवर्धत न मयेतदलं राजन् सुखं वस्तुमुदञ्चनं पृथुदेहि पदं मह्यं यत्त्वाहं शरणं गता ततादाय साराज्ञ क्षिप्ता राजन् सरोवरे तदावृत्यात्मना सोऽयं महामीनोऽन्ववर्धत नैतन्मे स्वस्तये राजन् नुदकं सलिलौकसः निधेहि रक्षायोगेन
ह्रदे मामविदासिनि इत्युक्तः सो नयन्मत्स्यं तत्र तत्राविदासिनि जलाशये सम्मितं तं समुद्रे प्राक्षिपज्झषं क्षिप्यमाणस्तमाहेद मिह मां मकरादयः अदन्त्यतिबला वीर मां नेहोत्स्रष्टुमर्हसि एवं विमोहितस्तेन वदता वल्गुभारतीं तमाह को भवानस्मान् मत्स्यरूपेण मोहयन् नैवं वीर्यो जलचरो दृष्टोऽस्माभिः श्रुतोऽपि च यो भवान् योजनशत मह्नाभिव्यानशेषरः नूनं त्वं भगवान् साक्षाद् धरिर्नारायणोऽव्ययः अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थं भवता धृतं न तेरविन्दाक्षपदोपसर्पणं मृषा भवेत् सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मनां सता मदीदृशो यद्वपुरद्भुतं हि नः श्रीशुक उवाच इति ब्रुवाणं नृपतिं जगत्पतिः सत्यव्रतं मत्स्यवपुर्युगक्षये विहर्तु कामः प्रलयार्णवे ब्रवीच चिकीर्षुरेकान्तजनप्रियः प्रियं श्रीभगवानुवाच सप्तमेऽद्यतनादूर्ध्व महन्नेतदरिन्दम निमङ्क्षत्यप्ययाम्भोधौ त्रैलोक्यं भूर्भुवादिकं त्रिलोक्यां लीयमानायां संवर्ताम्भसि वै तदा उपस्थास्यति नौः काचिद् विशाला त्वां मयेरिता त्वं तावदोषधीः सर्वा बीजान्युच्चावचानि च सप्तर्षिभिः परिवृतः सर्वसत्त्वोपबृंहितः आरुह्य बृहतीं नावं विचरिष्यस्य विक्लवः एकार्णवे निरालोके ऋषीणामेव वर्चसा दोधूयमानां तां नावं समीरेण बलीयसा उपस्थितस्य मे शृङ्गे निबध्नीः महाहिना अहं त्वामृषिभिः साकं सह नावमुदन्वती विकर्षन् विचरिष्यामि यावद्ब्राह्मी निशा प्रभो मदीयं महिमानं च परं ब्रह्मेति शब्दितं वेत्स्यस्यनुगृहीतं मे सम्प्रश्नैर्बिवृतं हृदि इत्थमादिश्य राजानं हरिरन्तरधीयत स्वोन्वैक्षत तं कालं यं हृषीकेश आदिशत् आस्तीर्यदर्भान् प्राक्कूलान् राजर्षिः प्रागुदङ्मुखः निशसाद हरेः पादौ चिन्तयन्मत्स्यरूपिणः ततः समुद्र उद्वेलः सर्वतः प्लावयन् महीं वर्धमानो महामेघैर्वर्षद्भिः समदृश्यत ध्यायन् भगवदादेशं ददृशे नावमागतां तामारुरोह विप्रेन्द्रैरादायौषधिभिरुधः तमूचुर्मुनयः प्रीता राजन् ध्यायस्व केशवं स वै नः सङ्कटादस्मादविता संविधास्यति सोऽनुध्यातस्ततो राज्ञा प्रादुरासीन्महार्णवे एकशृङ्गधरो मत्स्यो
हैमो नियुतयो जनः निबध्य नावं तच्छृङ्गे यथोक्तो हरिणा पुरा वरत्रेणाहिना तुष्टावमधुसूदनम् राजोवाच अनाद्यविद्योपहतात्मसंविदस्तन्मूलसंसारपरिश्रमातुराः यदृच्छयेहोपसृता यमाप्नुयुर्विमुक्तिदो नः परमो गुरुर्भवान् जनो बुधोऽयं निजकर्मबन्धनः सुखेच्छया कर्म समीहते सुखम् यत्सेवया तां विधुनोत्यसन्मतिं ग्रन्थिं स भिन्द्याद्धृदयं स नो गुरुः यत्सेवयाग्नेरिवरुद्ररोदनं पुमान् विजह्यान्मलमात्मनस्तमः भजेत वर्णं निजमेषसोऽव्ययो भूयात् स ईशः परमो गुरोर्गुरुः न यत्प्रसादायुतभागलेश मन्ये च देवा गुरवो जनाः स्वयं कर्तुं समेताः प्रभवन्ति पुंसस्तमीश्वरं त्वां शरणं प्रपद्ये अचक्षुरन्धस्य यथाग्रणीः कृतस्तथा जनस्या विदुषो बुधो गुरुः त्वमर्कदृक्सर्वदृशां समीक्षणो वृतो गुरुर्नः स्वगतिं बुभुत्सतां जनो जनस्यादिशते सतीं मतिं यया प्रपद्येत दुरत्ययं तमः त्वं त्वव्ययं ज्ञानममोघमञ्जसा प्रपद्यते येन जनो निजं पदम् त्वं सर्वलोकस्य सुहृत्प्रियेश्वरो ह्यात्मा गुरुर्ज्ञानमभीष्टसिद्धिः तथापि लोको न भवन्तमन्धधीर्जानाति सन्तं हृदि बद्धकामः तं त्वामहं देववरं वरेण्यं प्रपद्यैशं प्रतिबोधनाय छिन्ध्यर्थदीपैर्भगवन् वचोभिर्ग्रन्थीन् हृदयान् बिवृणुष्वमोकः श्रीशुक उवाच इत्युक्तवन्तं नृपतिं भगवानादिपूरुषः मत्स्यरूपी महाम्भोधौ विहरन्स्तत्त्वमब्रवीत् पुराणसंहितां दिव्यां साङ्ख्ययोगक्रियावतीं सत्यव्रतस्य राजर्षेरात्मगुह्यमशेषतः अश्रौषीदृशिभिः साकमात्मतत्त्वमसंशयम् नाभ्यासीनो भगवता प्रोक्तं ब्रह्म सनातनम् अतीतप्रलयापाय उत्थिताय स वेधसे हत्वासुरं हयग्रीवं वेदान् प्रत्याहरद्धरिः स तु सत्यव्रतो राजा ज्ञानविज्ञानसंयुतः विष्णोः प्रसादात् कल्पेऽस्मिन् नासीद्वैवस्वतो मनुः सत्यव्रतस्य राजर्षेर्मायामत्स्यस्य सारङ्गिणः संवादं महदाख्यानं श्रुत्वा मुच्येत किल्बिषात् अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम् प्रलयपयसि धातुः सुप्तशक्तेर्मुखेभ्यः श्रुतिगणमपनीतं प्रत्युपादत्तः त्वा दितिजमकथयद् यो ब्रह्म सत्यव्रतानां तमहमखिलहेतुं जिह्ममीनं नतोऽस्मि। श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसहस्र्यां पारमहंस्यां संहितायाम् अष्टमस्कन्धे मत्स्यावतारचरितानुवर्णनं नाम चतुर्विंशोऽध्यायः।